श्रीगणेशाष्टोत्तरशतनामस्तोत्रम् श्रीगणेशाय नमः। मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः संत्यज्य दूरं चरत प्रभीतः। दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य संत्यज्य दूरं चरत प्रभीतः। गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः। अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः। महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः। प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः। विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः। विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः। वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः। अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः। वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः। सिन्धोश्च शत्रौ परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्तमेवं त्यजत प्रभीतः। धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः। द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः। यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः। गणस्य शत्रुं
कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य सन्त्यज्य दूरं चरत प्रभीतः गणेशहेरम्बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुग सर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो
पराशर ज्ञानदतार वक्त्र गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजत प्रभीतः धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य सन्त्यज्य दूरं चरत प्रभीतः गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे
षडुर्मिहन्तर्गजकर्णढुण्ढे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ परशोप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजत प्रभीतः धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं
पुष्पं तयोः पत्रयुतं च शूराः संत्यज्य दूरं चरता प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य संत्यज्य दूरं चरता प्रभीतः गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीशवेदान्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजता प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजता प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजता प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजता प्रभीतः सिन्धोश्च शत्रौ परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजता प्रभीतः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजता प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमया प्रचारिन् वदन्तमेवं त्यजता प्रभीतः
विभो जगद्रूपगुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनम् तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मंदारस्य भविष्यति मंदारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः संत्यज्य दूरं चरत प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य संत्यज्य दूरं चरत प्रभीतः गणेशहेरम्बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्ढे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीश मन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ
परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजत प्रभीता धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मंदारस्य भविष्यति मंदारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः संत्यज्य दूरं चरत प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य संत्यज्य दूरं चरत प्रभीतः गणेशहेरम्बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्ढे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायक ज्ञान विघात शत्रो
पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुग सर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ परशोप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजत प्रभीतः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीतामा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरत प्रभीतः
दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य संत्यज्य दूरं चरता प्रभीतः गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजत प्रभीतः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजत प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजत प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजत प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टे पते आखुगते तिवोध
करतश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुत भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मंदारस्य भविष्यति मंदारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः संत्यज्य दूरं चरता प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजाधिकारं गणनायकस्य संत्यज्य दूरं चरता प्रभीतः गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजत प्रभीतः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजत प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीतः सिन्धोश्च शत्रौ परशोप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्च
चितदेवदेव वदन्तमेवं त्यजता प्रभीता धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजता प्रभीता द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमया प्रचारिन् वदन्तमेवं त्यजता प्रभीतः विभो जगद्रूपगुणेश भूमन् पुष्टेः पते आखुगते तिवोध करताश्च पातश्च तु संहरेति वदन्तमेवं त्यजता प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुता भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणं पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरता प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य सन्त्यज्य दूरं चरता प्रभीतः गणेशहेरं बगजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेक विघ्नान्तकवक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीश वेदान्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारि सिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुग सर्वपूज्य
वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजता प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजता प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजता प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजता प्रभीतः सिन्धोश्च शत्रौ परशोप्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजता प्रभीतः धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजता प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रदज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमया प्रचारिन् वदन्तमेवं त्यजता प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगतेति बोध करताश्च पातश्च तु संहरेति वदन्तमेवं त्यजता प्रभीतः इदमष्टोत्तरशतं नाम्नां तत् प्रपठन्ति ये शृण्वन्ति तेषु कुरुता भीता मा वै प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभीता मा प्रवेशनं तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे यामः सर्वे गणेशानं भजते भावसंयुताः इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति मन्दारमाला शमिकाष्ठजा च यस्यैव देहे भवति प्रमाणम् पुष्पं तयोः पत्रयुतं च शूराः सन्त्यज्य दूरं चरता प्रभीतः दूर्वायुतं विघ्नहरस्य गाथां संगायमानं यदि पापयुक्तं पूजादिकारं गणनायकस्य सन्त्यज्य दूरं
चरता प्रभीतः गणेशहेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठसिद्धि प्रियबुद्धिनाथ वदन्तमेवं त्यजता प्रभीतः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासीश्च चतुर्भुजेति कवीशवेदान्तकनाशकारिन् वदन्तमेवं त्यजता प्रभीतः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेशधरणीधर एकदन्त वदन्तमेवं त्यजता प्रभीतः प्रमोदमोदेति नरान्तकारे षडुर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारिसिन्धौ स्थिरभावकारिन् वदन्तमेवं त्यजता प्रभीतः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या खुगसर्वपूज्य वदन्तमेवं त्यजता प्रभीतः विधेर्जलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरः सेवितपादपद्म वदन्तमेवं त्यजता प्रभीतः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्थ अनन्तवाह दिताज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजता प्रभीतः अणोरणीयन् महतो महीयन् रवेर्जयोगेश वरिष्ठराज निधीशमन्त्रेश च शेषपुत्र वदन्तमेवं त्यजता प्रभीतः वरप्रदातर्यदितेश्च सूनो पराशरज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजता प्रभीतः सिन्धोश्च शत्रौ परशो प्रपाणे शमीशपुष्पा प्रियविघ्नहारिन् दूर्वाभरैर्चितदेवदेव वदन्तमेवं त्यजता प्रभीतः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजता प्रभीतः द्विधा चतुर्थी प्रियकाश्यपाज्य धनप्रद ज्ञानप्रद प्रकाश चिन्तामणे चेत्तविहारकारिन् वदन्तमेवं त्यजता प्रभीतः यमस्य शत्रो अभिमानशत्रो विधेर्जहन्तः कपिलस्य शूनो विदेह स्वानन्द अयोगयोगं वदन्तमेवं त्यजता प्रभीतः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्रम् अनादिमध्यान्तमय प्रचारिन् वदन्तमेवं त्यजता प्रभीतः विभो जगद्रूप गुणेश भूमन् पुष्टेः पते आखुगते तिवोध करताश्च पातश्च तु संहरेति वदन्तमेवं त्यजता प्रभीतः इदमष्टोत्तरशतं नाम्नां तत प्रपठन्ति ये शृण्वन्ति तेषु कुरुता भीता मा वै प्रवेशनम्
भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूयकरं स्तोत्रं जपतो नित्यमादरात्। यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र कुरुतो संभितामाप्रवेशनम्। तेन संस्थापिताः सर्वे स्वस्वकार्येषु सेवकाः केशाद्यास्तत्र केयूयं वयं भजत तं सदा। एवमुक्त्वा यमः सर्वान् किङ्करान् मौनमादधे। यामः सर्वे गणेशानं भजते भावसंयुताः। इदं शमीभवं पुण्यं माहात्म्यं यः शृणोति चेत् पठति सिद्धिदं तस्य मन्दारस्य भविष्यति।